सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। कश्चन बालः सप्तमकक्षायाम् अधीते सः। तस्य गृहस्य पुरतः कश्चन पनसवृक्षः तिष्ठति। तस्य फलं यदा पक्वं तदा माता तत् फलं कर्तयित्वा फलदलानि पृथक् कृत्य पुत्रद्वारा 5 द्रोणान् आनायितवती। फलदलानि तेषु स्थापितानि। तदा बालः अचिन्तयत्, इदानीं माता मह्यम् एकं फलद्रोणं ददाति इति। किन्तु माता एकं द्रोणं तस्य हस्ते निक्षिप्य अवदत्, एतं भगवतः पुरतः समर्प्य आगच्छ इति। बालेन तथैव कृतम्। ततः माता द्रोणद्वयं तस्य हस्ते निक्षिप्य एतयोः एकैकं ज्येष्ठपितृव्यायै कनिष्ठपितृव्यायै च दत्त्वा आगच्छ इति अवदत्। असन्तोषेण एव बालः पितृव्ययोः गृहं गत्वा फलद्रोणं समर्प्य आगतः। माता पुनः एकं द्रोणं पुत्रस्य हस्ते निक्षिप्य एतं प्रतिवेशिन्यै वृद्धायै दत्त्वा आगच्छ इति असूचयत्। बालः मातुः आदेशम् अपालयत्। किन्तु वृद्धागृहतः आगमनावसरे तस्य मुखं म्लानम् आसीत्। ततः माता अन्तिमद्रोणतः एकं फलदलं स्वीकृत्य तस्मै दत्त्वा, वत्स, खाद एतत् इति अवदत्। तदा बालः अपृच्छत्, अम्बा, फलस्य भूयान् भागः अन्येभ्यः भवत्या दापितः। मह्यं तु अल्पम् एव दत्तं, किमर्थम् एवम् इति। तदा माता अवदत्, वत्स, पनसवृक्षः भगवतः अनुग्रहेण प्रवृद्धः। फलम् अपि तदनुग्रहेण एव प्राप्तम्। अतः आदौ फलस्य कश्चन भागः भगवते निवेदितः। अस्माकं कष्टसुखादिषु सहभागं कुर्वन्ति बान्धवाः एव। अतः तेभ्यः अपि कश्चन भागः दत्तः। वृद्धा तु अनाथा, सा मातृवत् द्रष्टव्या अस्माभिः। तस्मात् तस्यै अपि फलदलानि दत्तानि। सर्वेभ्यः वितीर्य यत् शिष्येत तदेव सेवनीयम् अस्माभिः। येभ्यः वितीर्णं तेषां शुभाशिषः एव अस्मान् रक्षन्ति आजीवनं। संविभागस्य अनन्तरं सेवनम् इत्येतत् तत्त्वम् अस्माकं जीवनसूत्रं स्यात् इति। एतस्य श्रवणात् तेन बालेन नूतना जीवनदृष्टिः प्राप्ता। अहं, मह्यं, मम इत्यादि चिन्तनं सः परित्यक्तवान्। अयम् एव बालः अग्रे आचार्यः विनोबा भावे इति ख्यातः अभवत्।